हरिः ॐ श्रीगुरुभ्यो नमः श्रीमूकपञ्चशती कडाक्षशतकम् कामाक्षि केऽिसुजनास्त्वदबाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः कुटुम्बपोषाः नत्तं दिवप्रसवभू नयना भवन्ती कामाक्षिकेऽिसुजनास्त्वदभाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तं सकल्पितशघोरकुडुम्बपोषाः नत्तं दिवप्रसवभो नयना भवन्ति नीलोत्बलप्रसवगान्ति निदर्शनेन कारुण्यविप्रमजुषा तव वीक्षणेन कामाक्षि कर्म जलतेः कलशीसुदेन पाशत्रया त्वयममी परिमोचनीयाः नीलोत्बलप्रसवगान्ति निदर्शनेन कारुण्यविप्रमजुषा तव वीक्षणेन कामाक्षिकर्म जलतेः कलशीसुदेन पाशत्रया त्वयममी परिमोचनीयाः अद्यन्तसञ्जलमकृत्रिमञ्जनं किं जङ्गारपङ्गिरहिता किमु भृङ्गमाला धूमाङ्गुरक्किमुहुदाशन सङ्गहीनः कामाक्षिनेत्ररुचिनीलिम कन्दलिते अद्यन्तसञ्जलमकृत्रिम मञ्जनं किं जङ्गारपङ्गिरहिता किमु भृङ्गमाला धूमाङ्गुरक्किमुहुदाशन सङ्गहीनः कामाक्षिनेत्ररुचिनीलिम कन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ती बीजाय विप्रममदोदय कूर्निताय गन्धर्पतर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवि तृकञ्जलाय कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ती बीजाय विप्रममदोदय कूर्निताय गन्धर्पतर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवि त्रिकञ्जलाय दर्भाङ्गुरो मगरकेदन विप्रमाणां निन्ताङ्गुरो विदलितोत् बलसाधुरीणां दीपाङ्गुरो भवतमिस्र कदम्बकानां कामाक्षि बालयतु दर्भाङ्गुरो मगरकेदन विप्रमाणां निन्ताङ्गुरो विदलितोत्पलसाधुरीणां दीपाङ्गुरो मिश्र कदम्बकानां कामाक्षि बालयतु मां त्वदभाङ्गपादः कैवल्यदिव्यमणिरोहनपर्वदेभ्यः कारुण्यनिर्जरभय कृतमज्जनेभ्यः कामाक्षि किङ्गरितशङ्करम् आनसेभ्यः देव्यो नमोऽस्तु तव वीक्षण विप्रमेभ्यः कैवल्यदिव्यमणिरोहण पर्वतेभ्यः कारुण्यनिर्जरभय कृतमज्जनेभ्यः कामाक्षि किङ्गरितशङ्करम् आनसेभ्यः देभ्यो नमोऽस्तु तव वीक्षण विप्रमेभ्यः अल्पीय एव नवमुत्पलम् अम्बहीना मीनस्य वा सरणिरं पुरुषां च किं वा दूरे मञ्जनं च कामाक्षिवीक्षणऋषौ तव दर्कयामः अल्पीय एव नवमुत्पलम् अम्बहीना मीनस्य वा सरणिरं पुरुषां च किं वा दूरे मञ्जनं च कामाक्षिवीक्षणऋषौ तव दर्कयामः मिश्रीभव भसितपङ्गिल शाङ्करोरः सीमाङ्गने किमपि रिङ्गन मादतानह, हेलावतु दलित श्रवणोद्बलोऽसौ कामाक्षिबाल इव राजति ते कडाक्षः मिश्रीभव भसितपङ्गिल शाङ्करोरः सीमाङ्गने किमपि रिङ्गन मादतानः हेलावतु दलित बाल इव राजति ते कडाक्षः प्रौढीकरोति विदुषां नवसूक्तिताडीचूडादवीषुबुदकोकिललाल्यमानं लाल्यमानम् परिमलं च निरर्कलं ते कामाक्षिवीक्षणविलास वसन्तलक्ष्मीः प्रौढीकरोति विदुषां नवसूक्तिताडी चूडादवी शुबुधकोकिललाल्यमानं मात्विरसं परिमलं च निरर्कलं ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः कूलंगशं विदनुते करुणाम्बुवर्षी सारस्वतं सुकृतिन सुलभं प्रवाहम् तुच्छीकरोति यमुनां बुदरङ्गपङ्गिन् कामाक्षि किं तव कडाक्ष कडाक्षमहाम्बुवाहः कूलङ्गसंविदनुते करुणाम्बुवर्षी सारस्वतं सुकृतिन सुलभं प्रवाहं तुच्छीकरोति यमुना बुधरङ्गपङ्गिं कामाक्षि किं तव कडाक्षमहाम्बुवाहः जाकर्ति देवि करुणा शुगसुन्दरी ते मरीचिपुञ्ज कामाक्षिनिर्भरकडाक्षमरीचिपुञ्जमाहेन्द्रनीलमणिपञ्जर मध्यपागे जाकर्ति देवि करुणा शुगसुन्दरी ते ताडङ्गरत्नरुचिताडिमखण्डशोणे कामाक्षि मरीचिपुञ्ज माहेन्द्रनीलमणिपञ्जर मध्यपागे सत्कुवलयस्य सगोत्रभावात् आक्रामधिश्रुतिमसौ तव दृष्टिपादः किंचस्फुटं कुडिलतां प्रगडीकरोति ब्रूवल्लरीपरिचितस्य फलं किमेदत् सत्कुवलयस्य सगोत्रभावात् आक्रामदिश्रुतिमसौ तव दृष्टिपादः किंचस्फुटं कुडिलतां प्रगडीकरोति परिचितस्य फलं किमेदत् येषा तवाक्षिसुषमा विषमायुधस्य नारा च वर्षलहरीनगराजकन्ये स्पष्टं करोति शतता हृतिधैर्यमुत्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः एषा तवाक्षि सुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकन्ये स्पष्टम् करोति शतता हृदिधैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन परिकल्प्यमान त्रानेन भक्तमनसाम् करुणाकरेण कोणेन कोमलदृशस् को तव कामकोटी शोणेन शोषय शिवे मम शोगसिन्धुम् बाणेन पुष्पदनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस् को तव कामकोटी शोणेन शोषय शिवे मम शोगसिन्धुम् मारतृहामुकुडसीमणि लाल्यमाने मन्दागिनी बयसिते कुडिलं चरिष्णुः कामाक्षि गोपरपसात् वलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपादः मारतृहामुकुडसीमणि लाल्यमाने मन्दागिनी बयसिते कुडिलं चरिष्णुः कामाक्षि गोपरपसात् वलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपादः कामाक्षि संवलितमौक्तिककुण्डलांशो सञ्जत्सिदश्रवणचामर साधुरीकः स्तम्भे निरन्तरमपाङ्गम् अये भवत्या भक्तच्चगास्तिमगरत्वज मत्तहस्ती कामाक्षि संवलितमौक्तिककुण्डलांशु सञ्जत्सिदश्रवणचामर साधुरीकः स्तम्भे निरन्तरमपाङ्गम् अये भवत्या भक्तच्चगास्तिमगरत्वज मत्तःहस्ती यावत्कडाक्षरजनी समयागमस्ते कामाक्षि दावत चिरान्नमदां नराणाम् आविर्भवत्यमृततीदिति बिम्बमम्ब संविन्मयं हृदयपूर्व गिरीन्द्रशृङ्गे यावत्कडाक्षरजनी समयागमस्ते कामाक्षि धावत चिरान्नमदां नराणाम् आविर्भवत्यमृततीदि बिम्बमम्ब संविन्मयं हृदयपूर्व गिरीन्द्रशृङ्गे कामाक्षि कल्पविडपीव भवत्कडाक्षो दित्सुत्समस्तविभवं नमतां नराणाम् ृङ्गस्य नीलनलिनस्य चगान्तिसम्बत् सर्वस्वमेव हरतीति परं विचित्रम् कामाक्षिकल्पविडपीव भवत्कडाक्षो तित्सुत्समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च गान्तिसम्भत् सर्वस्वमेव हरतीति परं विचित्रम् अद्यन्तशीतलमनर्कलकर्मभागकाकोलहारिसुलभं सुमनोऽपिरेतत् पीयूषमेव तव वीक्षणम् अम्ब किं तु कामाक्षिनीलमिदमित्यय मे वेदः काकोलहारिसुलभम् सुमनोऽपिरेतत् पीयूषमेव तव वीक्षणम् अम्ब किं तु कामाक्षि नीलमिदमित्यय मे वेदः अज्ञादभक्तिरसम् अप्रसरत् विवेकम् अद्यन्तगर्वमनतीद समस्तशास्त्रम् अप्राप्तसत्यमस्यमीब कदं च मुक्तेः कामाक्षिनैव तव काङ्क्षति दृष्टिपादः अज्ञादभक्तिरसम् अप्रसरत् विवेकम् अद्यन्तगर्वमनतीद समस्तशास्त्रम् अप्राप्तसत्यमस्यमीभ कदं च मुक्तेः कामाक्षिनैव तव काङ्क्षति दृष्टिपादः पादेन लोचनरुचेः तव कामकोटी बोधेन पादकपयोदि भयातुराणां भूदेन तेन नवकाञ्चन गुण्डलांशु वीदेन शीतलय भूतर कन्यके पादेन लोचनरुचेः तव कामकोटी बोधेन पादकपयोदि भयातुराणां भूदेन तेन नवकाञ्चन गुण्डलांशु वीदेन शीतलय भूतर कन्यके माम् एतत्कडाक्षशतकं कनसाररम्यं भक्त्या सकृत्पडति तस्मै प्रसीदति किल कामकोटिः परमञ्जसौख्यम् एतत्कडाक्षशतकं कनसाररम्यं भक्त्या सकृत्पडति कृतनित्यकर्मा तस्मै प्रसीदति धरां किल कामकोटिः कडाक्षशतकं सम्पूर्णम्